पृतोस्तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हिर्युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसस्तुतान् अजीजनत्वत्करुणाङ्कुरानिव पितृसृष्टा निरतस्य शासनात् भवत्तपस्या निरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशिर्मनोहरं तदा भवत्तीर्थमिदं समागतो भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवं स्तवं जपन्तममीजलान्तरे भवन्तमासे विशतायुतं समाः भवत्सुखास्वादरसादमीष्वियान् बभूव कालो ध्रुववन्नशीघ्रता तपोभिरेषामतिमात्रवर्धिभिः सयज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवतात्मतां ययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पदकेन्द्रवाहनः विराजिचक्रादिवरायुधां शुभिर्भुजाभिरष्टाभिरुदञ्जितद्युतिः प्रचेतसां तावदयाचतामपि त्वमेव कारुण्यभराद्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा अवाप्यकान्तां तनयां महीरुहां तया रमध्वं दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तत्क्षणाश्च मां प्रयास्यते न्यगदो मुदैवतान् ततश्च ते भूतलरोदिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तां तनयामवाप्यतां त्वदुक्तकालं सुखिनो बिरेमिरे अवाप्य दक्षं च सुतं कृताद्वराः प्रचेतसो नारदलब्धया धिया अवापरानन्दपदं तदा विदस्त्वमीश वातालयनाथ पाहि मां श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द आनन्दचिन्मयने शरणं श्रीचोट्टानिक्कर भगवति अम्मये शरणं नारायण अखिलगुरो भगवन्नमस्ते।